गणादीन् पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुरसितम् तारेण रुद्धम् एतत्तममनुस्वरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादसन्धानम् संहितासन्धिः शैषा गणेशी विद्या गणकर्षिः निसर्गायत्रे छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारणं रथं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णघोरक्तवाससं रक्तगन्धानुलिप्ताङ्गो रक्तपुष्पैः सुपूजितं भक्तानुकम्बिनं देवं जगत्कारणवच्छिदम् आविर्भूतं च सत्यानो प्रकृतेः पुरुषात् परम् एवं ध्यायति यो